ओम श्री गणेशाय नमः। अथ श्री हनुमत पंचचामर। नमोस्तु ते हनुमते दयावते मनोगते सुवर्ण पर्वताकृते नभस्वतः सुतायते न चांजनेयते समो जगत्त्रये महामते पराक्रमे वचः कमे समस्त सिद्धि संक्रमे रविं ग्रसिष्णुरुत्पतन् फलेच्छया शिशुर्भवान् रवेर्गृहीत्वा मनो समस्त वेदशास्त्रकम् भवन मनोज्ञ भाषणं बभूव कर्णभूषणं रघुत्तमस्य मानसाम्बुजस्य पूर्णतोषणं धरात्मजापतिं भवान् विभावयन् जगत्पतिं जगाम रामदासतां समस्तलोकविश्रुतां विलङ्घ्य वारिधिं जवात् विलोक्य दीनजानकीं दशाननस्य मानसं ददाह लङ्कया समं विलोक्य मातरं कृशां दशाननस्य तद्वने भवान् भाषत प्रियं मनोहरं च संस्कृतं समस्तदुष्टरक्षसां विनाशकालसूचनं चकार रावणाग्रतः नयेन वा भयेन वा महाबलो महाचलं समूह्य चौषधिप्रभं भवान् ररक्ष्य लक्ष्मणं भयावहे महावहे महोपकारिणं तदा भवन्तमात्मबान्धवं समस्तलोकबान्धवोऽप्यमन्यत स्वयं विभो भवांश्च यत्र यत्र तत् शृणोति रामकीर्तनं करोति तत्र तत्र भो सभास्पमस्तकाञ्जलिं प्रदेहि मे जनासुत त्वदीयभक्तिवैभवं विदेहि मे निरञ्जनं च रामदासदासताम् अगण्यपुण्यवान् भवान् अनन्यधन्यजीवनः विमुच्य मौक्तिकस्रजं ददौ धरात्मजा मुदा भवन्तमालिलिङ्गयद् रघुत्तमः स्वयं वदन् इदं हि मे हनुमतः प्रदेय सर्वमित्यहो विदेहराजनन्दिनी मनोहरे वरे परे विदेहमुक्तिदायके विदेहि मे मनोहरे क्षणं क्षणं निरीक्षणं भवेद्यथा मयि प्रभो तथा निवेदयस्वमद्यशां दशाननान्तके इदं च पञ्चचामरं गृहाणदासकल्पितं समीरणात्मसम्भव प्रमोदमान चेतसा रिपून् षडान्तरान् विनाशयासु दुर्मदान् पुनर्भवाख्यकर्दमात् विमुच्य पाहि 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 माम् नमोस्तु ते हनुमते दयावते मनोगते सुवर्ण पर्वताकृते नभस्वतः सुतायते न चांजनेयते समो जगत्त्रये महामते पराक्रमे वचः कमे समस्त सिद्धि संक्रमे रविं ग्रसिष्णुरुत्पतन् फलेच्छया शिशुर्भवान् रवेर्गृहीत्वा मनो समस्त वेदशास्त्रकम् भवन मनोज्ञ भाषणं बभूव कर्णभूषणं रघुत्तमस्य मानसाम्बुजस्य पूर्णतोषणं धरात्मजापतिं भवान् विभावयन् जगत्पतिं जगाम रामदासतां समस्तलोकविश्रुतां विलङ्घ्य वारिधिं जवात् विलोक्य दीनजानकीं दशाननस्य मानसं ददाह लङ्कया समं विलोक्य मातरं कृशां दशाननस्य तद्वने भवान् भाषत प्रियं मनोहरं च संस्कृतं समस्तदुष्टरक्षसां विनाशकालसूचनं चकार रावणाग्रतः
नयेन वा भयेन वा महाबलो महाचलं समुह्य चौषधिप्रभं भवान् रक्ष्य लक्ष्मणं भयावहे महावहे महोपकारिणं तदा भवन्तमात्मबान्धवं समस्तलोकबान्धवोऽप्यमन्यत स्वयं विभो भवांश्च यत्र यत्र तत् शृणोति रामकीर्तनं करोति तत्र तत्र भो सभास्पमस्तकाञ्जलिं प्रदेहि मे जनासुत त्वदीयभक्तिवैभवं विदेहि मे निरञ्जनं च रामदासदासताम् अगण्यपुण्यवान् भवान् अनन्यधन्यजीवनः विमुच्य मौक्तिकस्रजं ददोधरात्मजा मुदा भवन्तमालिलिङ्गयद् रघुत्तमः स्वयं वदन् इदं हि मे हनुमतः प्रदेय सर्वमित्यहो विदेहराजनन्दिनी मनोहरे वरे परे विदेहमुक्तिदायके विदेहि मे मनोहरे क्षणं क्षणं निरीक्षणं भवेद्यथा मयि प्रभो तथा निवेदयस्वमद्यशां दशाननान्तकी इदं च पञ्चचामरं गृहाणदासकल्पितं समीरणात्मसम्भव प्रमोदमानचेतसा रिपून् षडान्तरान् विनाशयासु दुर्मदान् पुनर्भवाख्यकर्दमात् विमुच्य पाहि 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 माम् नमोऽस्तु ते हनुमते दयावते मनोगते सुवर्णपर्वताकृते नभस्वतः सुतायते न चाञ्जनेयते समो जगत्त्रये महामते पराक्रमे वचः कमे समस्तसिद्धिसङ्क्रमे रविं ग्रसिष्णुरुत्पतन् फलेच्छया शिशुर्भवान् रवेर्गृहीतवामनो समस्तवेदशास्त्रकम् भवन्मनोज्ञभाषणं बभूव कर्णभूषणं रघुत्तमस्य मानसाम्बुजस्य पूर्णतोषणं धरात्मजापतिं भवान् विभावयन् जगत्पतिं जगाम रामदासतां समस्तलोकविसृतां विलङ्घ्य वारिधिं जवात् विलोक्य दीनजानकीं दशाननस्य मानसं ददाह लङ्कया समं विलोक्य मातरं कृशां दशाननस्य तद्वने भवान् भाषत प्रियं मनोहरं च संस्कृतं समस्तदुष्टरक्षसां विनाशकालशोचनं चकार रावणाग्रतः नयेन वा भयेन वा महाबलो महाचलं समुह्य चौषधिप्रभं भवान् रक्ष्य लक्ष्मणं भयावहे महावहे महोपकारिणं तदा भवन्तमात्मबान्धवं समस्तलोकबान्धवोऽप्यमन्यत स्वयं विभो भवांश्च यत्र यत्र तत् शृणोति रामकीर्तनं करोति तत्र तत्र भो सभास्पमस्तकाञ्जलिं प्रदेहि मे जनासुत त्वदीयभक्तिवैभवं विदेहि मे निरञ्जनं च रामदासदासताम् अगण्यपुण्यवान् भवान् अनन्यधन्यजीवनः विमुच्य मौक्तिकस्रजं ददोधरात्मजा मुदा भवन्तमालिलिङ्गयद् रघुत्तमः स्वयं वदन् इदं हि मे हनुमतः प्रदेय सर्वमित्यहो विदेहराजनन्दिनी मनोहरे वरे परे विदेहमुक्तिदायके विदेहि मे मनोहरे क्षणं क्षणं निरीक्षणं भवेद्यथा मयि प्रभो
तथा निवेदयस्वमद्यशां दशाननान्तकी इदं च पञ्चचामरं गृहाणदासकल्पितं समीरणात्मसम्भव प्रमोदमान चेतसा रिपून् षडान्तरान् विनाशयासु दुर्मदान् पुनर्भवाख्यकरदमात् विमुच्य पाहि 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 माम्। नमोऽस्तु ते हनूमते दयावते मनोगते सुवर्णपर्वताकृते नभस्वतः सुतायते न चाञ्जनेयते समो जगत्त्रये महामते पराक्रमे वचः कमे समस्तसिद्धिसङ्क्रमे रविं ग्रसिष्णुरुत्पतन् फलेच्छया शिशुर्भवान् रवेर्गृहीत्वा मनो समस्तवेदशास्त्रकम् भवन्मनोज्ञभाषणं बभूव कर्णभूषणं रघुत्तमस्य मानसाम्बुजस्य पूर्णतोषणं धरात्मजापतिं भवान् विभावयन् जगत्पतिं जगाम रामदासतां समस्तलोकविसृतां विलङ्घ्य वारिधिं जवात् विलोक्य दीनजानकीं दशाननस्य मानसं ददाह लङ्कया समं विलोक्य मातरं कृशां दशाननस्य तद्वने भवान् भाषत प्रियं मनोहरं च संस्कृतं समस्तदुष्टरक्षसां विनाशकालसूचनं चकार रावणाग्रतः नयेन वा भयेन वा महाबलो महाचलं समुह्य चौषधिप्रभं भवान् ररक्ष्य लक्ष्मणं भयावहे महावहे महोपकारिणं तदा भवन्तमात्मबान्धवं समस्तलोकबान्धवोऽप्यमन्यत स्वयं विभो भवांश्च यत्र यत्र तत् शृणोति रामकीर्तनं करोति तत्र तत्र भो सभास्पमस्तकाञ्जलिं प्रदेहि मे जनासुत त्वदीयभक्तिवैभवं विदेहि मे निरञ्जनं च रामदासदासताम् अगण्यपुण्यवान् भवान् अनन्यधन्यजीवनः विमुच्य मौक्तिकस्रजं ददौ धरात्मजा मुदा भवन्तमालिलिङ्गयद् रघुत्तमः स्वयं वदन् इदं हि मे हनूमतः प्रदेय सर्वमित्यहो विदेहराजनन्दिनी मनोहरे वरे परे विदेहमुक्तिदायके विदेहि मे मनोहरे क्षणं क्षणं निरीक्षणं भवेद्यथा मयि प्रभो तथा निवेदयस्वमद्यशां दशाननान्तकी इदं च पञ्चचामरं गृहाणदासकल्पितं समीरणात्मसम्भव प्रमोदमान चेतसा रिपून् षडान्तरान् विनाशयासु दुर्मदान् पुनर्भवाख्यकरदमात् विमुच्य पाहि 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 माम्। नमोऽस्तु ते हनूमते दयावते मनोगते सुवर्णपर्वताकृते नभस्वतः सुतायते न चाञ्जनेयते समो जगत्त्रये महामते पराक्रमे वचः कमे समस्तसिद्धिसङ्क्रमे रविं ग्रसिष्णुरुत्पतन् फलेच्छया शिशुर्भवान् रवेर्गृहीत्वा मनो समस्तवेदशास्त्रकम् भवन्मनोज्ञभाषणं बभूव कर्णभूषणं रघुत्तमस्य मानसाम्बुजस्य पूर्णतोषणं धरात्मजापतिं भवान् विभावयन् जगत्पतिं जगाम रामदासतां समस्तलोकविसृतां विलङ्घ्य वारिधिं जवात् विलोक्य दीनजानकीं दशाननस्य मानसं ददाह लङ्कया समं
विलोक्य मातरं कृशां दशाननस्य तद्वने भवान् भाषत प्रियं मनोहरं च संस्कृतं समस्तदुष्टरक्षसां विनाशकालशोचनं चकार रावणाग्रतः नयेन वा भयेन वा महाबलो महाचलं समुह्य चौषधिप्रभं भवान् ररक्ष्य लक्ष्मणं भयावहे महावहे महोपकारिणं तदा भवन्तमात्मबान्धवं समस्तलोकबान्धवोऽप्यमन्यत स्वयं विभो भवांश्च यत्र यत्र तत् शृणोति रामकीर्तनं करोति तत्र तत्र भो सभास्पमस्तकाञ्जलिं प्रदेहि मे जनासुत त्वदीयभक्तिवैभवं विदेहि मे निरञ्जनं च रामदासदासताम् अगण्यपुण्यवान् भवान् अनन्यधन्यजीवनः विमुच्य मौक्तिकस्रजं ददोधरात्मजा मुदा भवन्तमालिलिङ्गयद् रघोत्तमः स्वयं वदन् इदं हि मे हनूमतः प्रदेय सर्वमित्यहो विदेहराजनन्दिनी मनोहरे वरे परे विदेहमुक्तिदायके विदेहि मे मनोहरे क्षणं क्षणं निरीक्षणं भवेद्यथा मयि प्रभो तथा निवेदयस्वमद्यशां दशाननान्तकी इदं च पञ्चचामरं गृहाणदासकल्पितं समीरणात्मसम्भव प्रमोदमानचेतसा रिपून् षडान्तरान् विनाशयासु दुर्मदान् पुनर्भवाख्यकर्दमात् विमुच्य पाहि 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 माम् नमोऽस्तु ते हनूमते दयावते मनोगते सुवर्णपर्वताकृते नभस्वतः सुतायते न चाञ्जनेयते समो जगत्त्रये महामते पराक्रमे वचः कमे समस्तसिद्धिसङ्क्रमे रविं ग्रसिष्णुरुत्पतन् फलेच्छया शिशुर्भवान् रवेर्गृहीतवामनो समस्तवेदशास्त्रकम् भवन्मनोज्ञभाषणं बभूव कर्णभूषणं रघुत्तमस्य मानसाम्बुजस्य पूर्णतोषणं धरात्मजापतिं भवान् विभावयन् जगत्पतिं जगाम रामदासतां समस्तलोकविश्रुतां विलङ्घ्य वारिधिं जवात् विलोक्य दीनजानकीं दशाननस्य मानसं ददाह लङ्कया समं विलोक्य मातरं कृशां दशाननस्य तद्वने भवान् भाषत प्रियं मनोहरं च संस्कृतं समस्तदुष्टरक्षसां विनाशकालशोचनं चकार रावणाग्रतः नयेन वा भयेन वा महाबलो महाचलं समुह्य चौषधिप्रभं भवान् ररक्ष्य लक्ष्मणं भयावहे महावहे महोपकारिणं तदा भवन्तमात्मबान्धवं समस्तलोकबान्धवोऽप्यमन्यत स्वयं विभो भवांश्च यत्र यत्र तत् शृणोति रामकीर्तनं करोति तत्र तत्र भो सभास्पमस्तकाञ्जलिं प्रदेहि मे जनासुत त्वदीयभक्तिवैभवं विदेहि मे निरञ्जनं च रामदासदासताम् अगण्यपुण्यवान् भवान् अनन्यधन्यजीवनः विमुच्य मौक्तिकस्रजं ददोधरात्मजा मुदा भवन्तमालिलिङ्गयद् रघोत्तमः स्वयं वदन् इदं हि मे हनूमतः प्रदेय सर्वमित्यहो विदेहराजनन्दिनी मनोहरे वरे परे विदेहमुक्ति
मुक्तिदायके विदेहि मे मनोहरे क्षणं क्षणं निरीक्षणं भवेद्यथा मयि प्रभो तथा निवेदयस्वमद्यशां दशाननान्तकी इदं च पञ्चचामरं गृहाण दासकल्पितं समीरणात्मसम्भव प्रमोदमान चेतसा रिपून् षडान्तरान् विनाशयासु दुर्मदान् पुनर्भवाख्यकर्दमात् विमुच्य पाहि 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 माम्। नमोऽस्तु ते हनुमते दयावते मनोगते सुवर्णपर्वताकृते नभस्वतः सुतायते न चाञ्जनेयते समो जगत्त्रये महामते पराक्रमे वचः कमे समस्तसिद्धिसङ्क्रमे रविं ग्रसिष्णुरुत्पतन् फलेच्छया शिशुर्भवान् रवेर्गृहीतवामनो समस्तवेदशास्त्रकम् भवन्मनोज्ञभाषणं बभूव कर्णभूषणं रघुत्तमस्य मानसाम्बुजस्य पूर्णतोषणं धरात्मजापतिं भवान् विभावयन् जगत्पतिं जगाम रामदासतां समस्तलोकविश्रुतां विलङ्घ्य वारिधिं जवात् विलोक्य दीनजानकीं दशाननस्य मानसं ददाह लङ्कया समं विलोक्य मातरं कृशां दशाननस्य तद्वने भवान् भाषत प्रियं मनोहरं च संस्कृतं समस्तदुष्टरक्षसां विनाशकालसूचनं चकार रावणाग्रतः नयेन वा भयेन वा महाबलो महाचलं समुह्य चौषधिप्रभं भवान् रक्ष्य लक्ष्मणं भयावहे महावहे महोपकारिणं तदा भवन्तमात्मबान्धवं समस्तलोकबान्धवोऽप्यमन्यत स्वयं विभो भवांश्च यत्र यत्र तत् शृणोति रामकीर्तनं करोति तत्र तत्र भो सभास्पमस्तकाञ्जलिं प्रदेहि मे जनासुत त्वदीयभक्तिवैभवं विदेहि मे निरञ्जनं च रामदासदासताम् अगण्यपुण्यवान् भवान् अनन्यधन्यजीवनः विमुच्य मौक्तिकस्रजं ददौ धरात्मजा मुदा भवन्तमालिलिङ्गयद् रघुत्तमः स्वयं वदन् इदं हि मे हनुमतः प्रदेय सर्वमित्यहो विदेहराजनन्दिनी मनोहरे वरे परे विदेहमुक्तिदायके विदेहि मे मनोहरे क्षणं क्षणं निरीक्षणं भवेद्यथा मयि प्रभो तथा निवेदयस्वमद्यशां दशाननान्तकी इदं च पञ्चचामरं गृहाण दासकल्पितं समीरणात्मसम्भव प्रमोदमान चेतसा रिपून् षडान्तरान् विनाशयासु दुर्मदान् पुनर्भवाख्यकर्दमात् विमुच्य पाहि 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 माम्। नमोऽस्तु ते हनुमते दयावते मनोगते सुवर्णपर्वताकृते नभस्वतः सुतायते न चाञ्जनेयते समो जगत्त्रये महामते पराक्रमे वचः कमे समस्तसिद्धिसङ्क्रमे रविं ग्रसिष्णुरुत्पतन् फलेच्छया शिशुर्भवान् रवेर्गृहीतवामनो समस्तवेदशास्त्रकम् भवन्मनोज्ञभाषणं बभूव कर्णभूषणं रघुत्तमस्य मानसाम्बुजस्य पूर्णतोषणं धरात्मजापतिं भवान् विभावयन् जगत्पतिं जगाम रामदासतां समस्तलोकविश्रुतां
विलङ्घ्य वारिधिं जवात् विलोक्य दीनजानकीं दशाननस्य मानसं ददाह लङ्कया समं विलोक्य मातरं कृशां दशाननस्य तद्वने भवान् भाषत प्रियं मनोहरं च संस्कृतं समस्तदुष्टरक्षसां विनाशकालशोचनं चकार रावणाग्रतः नयेन वा भयेन वा महाबलो महाचलं समूह्य चौषधिप्रभं भवान् ररक्ष्य लक्ष्मणं भयावहे महावहे महोपकारिणं तदा भवन्तमात्मबान्धवं समस्तलोकबान्धवोऽप्यमन्यत स्वयं विभो भवांश्च यत्र यत्र तत् शृणोति रामकीर्तनं करोति तत्र तत्र भो सभास्पमस्तकाञ्जलिं प्रदेहि मे जनासुत त्वदीयभक्तिवैभवं विदेहि मे निरञ्जनं च रामदासदासताम् अगण्यपुण्यवान् भवान् अनन्यधन्यजीवनः विमुच्य मौक्तिकस्रजं ददौ धरात्मजा मुदा भवन्तमालिलिङ्गयद् रघुत्तमः स्वयं वदन् इदं हि मे हनूमतः प्रदेय सर्वमित्यहो विदेहराजनन्दिनी मनोहरे वरे परे विदेहमुक्तिदायके विदेहि मे मनोहरे क्षणं क्षणं निरीक्षणं भवेद्यथा मयि प्रभो तथा निवेदयस्वमद्यशां दशाननान्तकी इदं च पञ्चचामरं गृहाणदासकल्पितं समीरणात्मसम्भव प्रमोदमान चेतसा रिपून् षडान्तरान् विनाशयासु दुर्मदान् पुनर्भवाख्यकर्दमात् विमुच्य पाहि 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 माम् नमोऽस्तु ते हनूमते दयावते मनोगते सुवर्णपर्वताकृते नभस्वतः सुतायते न चाञ्जनेयते समो जगत्त्रये महामते पराक्रमे वचः कमे समस्तसिद्धिसङ्क्रमे रविं ग्रसिष्णुरुत्पतन् फलेच्छया शिशुर्भवान् रवेर्गृहीत्वा मनो समस्तवेदशास्त्रकं भवन्मनोज्ञभाषणं बभूव कर्णभूषणं रघुत्तमस्य मानसाम्बुजस्य पूर्णतोषणं धरात्मजापतिं भवान् विभावयन् जगत्पतिं जगाम रामदासतां समस्तलोकविश्रुतां विलङ्घ्य वारिधिं जवात् विलोक्य दीनजानकीं दशाननस्य मानसं ददाह लङ्कया समं विलोक्य मातरं कृशां दशाननस्य तद्वने भवान् भाषत प्रियं मनोहरं च संस्कृतं समस्तदुष्टरक्षसां विनाशकालशोचनं चकार रावणाग्रतः नयेन वा भयेन वा महाबलो महाचलं समूह्य चौषधिप्रभं भवान् ररक्ष्य लक्ष्मणं भयावहे महावहे महोपकारिणं तदा भवन्तमात्मबान्धवं समस्तलोकबान्धवोऽप्यमन्यत स्वयं विभो भवांश्च यत्र यत्र तत् शृणोति रामकीर्तनं करोति तत्र तत्र भो सभास्पमस्तकाञ्जलिं प्रदेहि मे जनासुत त्वदीयभक्तिवैभवं विदेहि मे निरञ्जनं च रामदासदासताम् अगण्यपुण्यवान् भवान् अनन्यधन्यजीवनः विमुच्य मौक्तिकस्रजं ददौ धरात्मजा मुदा भवन्तमालिलिङ्गयद् रघुत्तमः स्वयं वदन् इदं हि मे हनूमतः प्रदेय सर्वमित्यहो
मित्यहो विदेहराजनन्दिनी मनोहरे वरे परे विदेहमुक्तिदायके विदेहि मे मनोहरे क्षणं क्षणं निरीक्षणं भवेद्यथा मयि प्रभो तथा निवेदयस्वमद्यशां दशाननान्तकी इदं च पञ्चचामरं गृहाणदासकल्पितं समीरणात्मसम्भव प्रमोदमान चेतसा रिपून् षडान्तरान् विनाशयासु दुर्मदान् पुनर्भवाख्यकर्दमात् विमुच्य पाहि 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 माम् नमोऽस्तु ते हनुमते दयावते मनोगते सुवर्णपर्वताकृते नभस्वतः सुतायते न चाञ्जनेयते समो जगत्त्रये महामते पराक्रमे वचः कमे समस्तसिद्धिसङ्क्रमे रविं ग्रसिष्णुरुत्पतन् फलेच्छया शिशुर्भवान् रवेर्गृहीतवामनो समस्तवेदशास्त्रकम् भवन्मनोज्ञभाषणं बभूव कर्णभूषणं रघुत्तमस्य मानसाम्बुजस्य पूर्णतोषणं धरात्मजापतिं भवान् विभावयन् जगत्पतिं जगाम रामदासतां समस्तलोकविश्रुतां विलङ्घ्य वारिधिं जवात् विलोक्य दीनजानकीं दशाननस्य मानसं ददाह लङ्कया समं विलोक्य मातरं कृशां दशाननस्य तद्वने भवान् भाषत प्रियं मनोहरं च संस्कृतं समस्तदुष्टरक्षसां विनाशकालशोचनं चकार रावणाग्रतः नयेन वा भयेन वा महाबलो महाचलं समुह्य चौषधिप्रभं भवान् ररक्ष्य लक्ष्मणं भयावहे महावहे महोपकारिणं तदा भवन्तमात्मबान्धवं समस्तलोकबान्धवोऽप्यमन्यत स्वयं विभो भवांश्च यत्र यत्र तत् शृणोति रामकीर्तनं करोति तत्र तत्र भो सभास्पमस्तकाञ्जलिं प्रदेहि मे जनासुत त्वदीयभक्तिवैभवं विदेहि मे निरञ्जनं च रामदासदासताम् अगण्यपुण्यवान् भवान् अनन्यधन्यजीवनः विमुच्य मौक्तिकस्रजं ददौ धरात्मजा मुदा भवन्तमालिलिङ्गयद् रघुत्तमः स्वयं वदन् इदं हि मे हनुमतः प्रदेय सर्वमित्यहो विदेहराजनन्दिनी मनोहरे वरे परे विदेहमुक्तिदायके विदेहि मे मनोहरे क्षणं क्षणं निरीक्षणं भवेद्यथा मयि प्रभो तथा निवेदयस्वमद्यशां दशाननान्तकी इदं च पञ्चचामरं गृहाणदासकल्पितं समीरणात्मसम्भव प्रमोदमान चेतसा रिपून् षडान्तरान् विनाशयासु दुर्मदान् पुनर्भवाख्यकर्दमात् विमुच्य पाहि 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 माम् नमोऽस्तु ते हनुमते दयावते मनोगते सुवर्णपर्वताकृते नभस्वतः सुतायते न चाञ्जनेयते समो जगत्त्रये महामते पराक्रमे वचः कमे समस्तसिद्धिसङ्क्रमे रविं ग्रसिष्णुरुत्पतन् फलेच्छया शिशुर्भवान् रवेर्गृहीतवामनो समस्तवेदशास्त्रकम्
भवन्मनोज्ञभाषणं बभूव कर्णभूषणं रघुत्तमस्य मानसाम्बुजस्य पूर्णतोषणं धरात्मजापतिं भवान् विभावयन् जगत्पतिं जगाम रामदासतां समस्तलोकविश्रुतां विलङ्घ्य वारिधिं जवात् विलोक्य दीनजानकीं दशाननस्य मानसं ददाह लङ्कया समं विलोक्य मातरं कृशां दशाननस्य तद्वने भवान् भाषत प्रियं मनोहरं च संस्कृतं समस्तदुष्टरक्षसां विनाशकालशोचनं चकार रावणाग्रतः नयेन वा भयेन वा महाबलो महाचलं समूह्य चौषधिप्रभं भवान् रक्ष्य लक्ष्मणं भयावहे महावहे महोपकारिणं तदा भवन्तमात्मबान्धवं समस्तलोकबान्धवोऽप्यमन्यत स्वयं विभो भवांश्च यत्र यत्र तत् शृणोति रामकीर्तनं करोति तत्र तत्र भो सभास्पमस्तकाञ्जलिं प्रदेहि मे जनासुत त्वदीयभक्तिवैभवं विदेहि मे निरञ्जनं च रामदासदासताम् अगण्यपुण्यवान् भवान् अनन्यधन्यजीवनः विमुच्य मौक्तिकस्रजं ददौ धरात्मजा मुदा भवन्तमालिलिङ्गयद् रघुत्तमः स्वयं वदन् इदं हि मे हनुमतः प्रदेय सर्वमित्यहो विदेहराजनन्दिनी मनोहरे वरे परे विदेहमुक्तिदायके विदेहि मे मनोहरे क्षणं क्षणं निरीक्षणं भवेद्यथा मयि प्रभो तथा निवेदयस्वमद्यशां दशाननान्तकी इदं च पञ्चचामरं गृहाण दासकल्पितं समीरणात्मसम्भव प्रमोदमान चेतसा रिपून् षडान्तरान् विनाशयासु दुर्मदान् पुनर्भवाख्यकर्दमात् विमुच्य पाहि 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 माम् नमोऽस्तु ते हनुमते दयावते मनोगते सुवर्णपर्वताकृते नभस्वतः सुतायते न चाञ्जनेयते समो जगत्त्रये महामते पराक्रमे वचः कमे समस्तसिद्धिसङ्क्रमे रविं ग्रसिष्णुरुत्पतन् फलेच्छया शिशुर्भवान् रवेर्गृहीतवामनो समस्तवेदशास्त्रकम् भवन्मनोज्ञभाषणं बभूव कर्णभूषणं रघुत्तमस्य मानसाम्बुजस्य पूर्णतोषणं धरात्मजापतिं भवान् विभावयन् जगत्पतिं जगाम रामदासतां समस्तलोकविश्रुतां विलङ्घ्य वारिधिं जवात् विलोक्य दीनजानकीं दशाननस्य मानसं ददाह लङ्कया समं विलोक्य मातरं कृशां दशाननस्य तद्वने भवान् भाषत प्रियं मनोहरं च संस्कृतं समस्तदुष्टरक्षसां विनाशकालशोचनं चकार रावणाग्रतः नयेन वा भयेन वा महाबलो महाचलं समूह्य चौषधिप्रभं भवान् रक्ष्य लक्ष्मणं भयावहे महावहे महोपकारिणं तदा भवन्तमात्मबान्धवं समस्तलोकबान्धवोऽप्यमन्यत स्वयं विभो भवांश्च यत्र यत्र तत् शृणोति रामकीर्तनं करोति तत्र तत्र भो सभास्पमस्तकाञ्जलिं प्रदेहि मे जनासुत त्वदीयभक्तिवैभवं विदेहि मे निरञ्जनं च रामदासदासताम्
अगण्यपुण्यवान् भवान् अनन्यधन्यजीवनः विमुच्य मौक्तिकस्रजं ददौ धरात्मजा मुदा भवन्तमालिलिङ्गयद् रघुत्तमः स्वयं वदन् इदं हि मे हनुमतः प्रदेय सर्वमित्यहो विदेहराजनन्दिनी मनोहरे वरे परे विदेहमुक्तिदायके विदेहि मे मनोहरे क्षणं क्षणं निरीक्षणं भवेद्यथा मयि प्रभो तथा निवेदयस्वमद्यशां दशाननान्तके इदं च पञ्चचामरं गृहाणदासकल्पितं समीरणात्मसम्भव प्रमोदमानचेतसा रिपून् षडान्तरान् विनाशयासु दुर्मदान् पुनर्भवाख्यकर्दमात् विमुच्य पाहि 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 माम् नमोऽस्तु ते हनुमते दयावते मनोगते सुवर्णपर्वताकृते नभस्वतः सुतायते न चाञ्जनेयते समो जगत्त्रये महामते पराक्रमे वचः कमे समस्तसिद्धिसङ्क्रमे रविं ग्रसिष्णुरुत्पतन् फलेच्छया शिशुर्भवान् रवेर्गृहीतवामनो समस्तवेदशास्त्रकं भवन्मनोज्ञभाषणं बभूव कर्णभूषणं रघुत्तमस्य मानसाम्बुजस्य पूर्णतोषणं धरात्मजापतिं भवान् विभावयन् जगत्पतिं जगाम रामदासतां समस्तलोकविश्रुतां विलङ्घ्य वारिधिं जवात् विलोक्य दीनजानकीं दशाननस्य मानसं ददाह लङ्कया समं विलोक्य मातरं कृशां दशाननस्य तद्वने भवान् भाषत प्रियं मनोहरं च संस्कृतं समस्तदुष्टरक्षसां विनाशकालसूचनं चकार रावणाग्रतः नयेन वा भयेन वा महाबलो महाचलं समुह्य चौषधिप्रभं भवान् ररक्ष्य लक्ष्मणं भयावहे महावहे महोपकारिणं तदा भवन्तमात्मबान्धवं समस्तलोकबान्धवोऽप्यमन्यत स्वयं विभो भवांश्च यत्र यत्र तत् शृणोति रामकीर्तनं करोति तत्र तत्र भो सभास्पमस्तकाञ्जलिं प्रदेहि मे जनासुत त्वदीयभक्तिवैभवं विदेहि मे निरञ्जनं च रामदासदासताम् अगण्यपुण्यवान् भवान् अनन्यधन्यजीवनः विमुच्य मौक्तिकस्रजं ददौ धरात्मजा मुदा भवन्तमालिलिङ्गयद् रघुत्तमः स्वयं वदन् इदं हि मे हनुमतः प्रदेय सर्वमित्यहो विदेहराजनन्दिनी मनोहरे वरे परे विदेहमुक्तिदायके विदेहि मे मनोहरे क्षणं क्षणं निरीक्षणं भवेद्यथा मयि प्रभो तथा निवेदयस्वमद्यशां दशाननान्तके इदं च पञ्चचामरं गृहाणदासकल्पितं समीरणात्मसम्भव प्रमोदमानचेतसा रिपून् षडान्तरान् विनाशयासु दुर्मदान् पुनर्भवाख्यकर्दमात् विमुच्य पाहि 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 माम् नमोऽस्तु ते हनुमते दयावते मनोगते सुवर्णपर्वताकृते नभस्वतः सुतायते न चाञ्जनेयते समो जगत्त्रये महामते पराक्रमे वचः कमे समस्तसिद्धिसङ्क्रमे रविं ग्रसिष्णुरुत्पतन् फलेच्छया शिशुर्भवान् रवेर्गृहीतवामनो
समस्तवेदशास्त्रकं भवन्मनोज्ञभाषणं बभूव कर्णभूषणं रघुत्तमस्य मानसाम्बुजस्य पूर्णतोषणं धरात्मजापतिं भवान् विभावयन् जगत्पतिं जगाम रामदासतां समस्तलोकविश्रुतां विलङ्घ्य वारिधिं जवात् विलोक्य दीनजानकीं दशाननस्य मानसं ददाह लङ्कया समं विलोक्य मातरं कृशां दशाननस्य तद्वने भवान् भाषत प्रियं मनोहरं च संस्कृतं समस्तदुष्टरक्षसां विनाशकालसूचनं चकार रावणाग्रतः नयेन वा भयेन वा महाबलो महाचलं समूह्य चौषधिप्रभं भवान् ररक्ष्य लक्ष्मणं भयावहे महावहे महोपकारिणं तदा भवन्तमात्मबान्धवं समस्तलोकबान्धवोऽप्यमन्यत स्वयं विभो भवांश्च यत्र यत्र तत् शृणोति रामकीर्तनं करोति तत्र तत्र भो सभास्पमस्तकाञ्जलिं प्रदेहि मे जनासुत त्वदीयभक्तिवैभवं विदेहि मे निरञ्जनं च रामदासदासताम् अगण्यपुण्यवान् भवान् अनन्यधन्यजीवनः विमुच्य मौक्तिकस्रजं ददौ धरात्मजा मुदा भवन्तमालिलिङ्गयद् रघुत्तमः स्वयं वदन् इदं हि मे हनुमतः प्रदेय सर्वमित्यहो विदेहराजनन्दिनी मनोहरे वरे परे विदेहमुक्तिदायके विदेहि मे मनोहरे क्षणं क्षणं निरीक्षणं भवेद्यथा मयि प्रभो तथा निवेदयस्वमद्यशां दशाननान्तकी इदं च पञ्चचामरं गृहाणदासकल्पितं समीरणात्मसम्भव प्रमोदमान चेतसा रिपून् षडान्तरान् विनाशयासु दुर्मदान् पुनर्भवाख्यकर्दमात् विमुच्य पाहि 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 माम् नमोऽस्तु ते हनुमते दयावते मनोगते सुवर्णपर्वताकृते नभस्वतः सुतायते न चाञ्जनेयते समो जगत्त्रये महामते पराक्रमे वचः कमे समस्तसिद्धिसङ्क्रमे रविं ग्रसिष्णुरुत्पतन् फलेच्छया शिशुर्भवान् रवेर्गृहीतवामनो समस्तवेदशास्त्रकम् भवन्मनोज्ञभाषणं बभूव कर्णभूषणं रघुत्तमस्य मानसाम्बुजस्य पूर्णतोषणं धरात्मजापतिं भवान् विभावयन् जगत्पतिं जगाम रामदासतां समस्तलोकविश्रुतां विलङ्घ्य वारिधिं जवात् विलोक्य दीनजानकीं दशाननस्य मानसं ददाह लङ्कया समं विलोक्य मातरं कृशां दशाननस्य तद्वने भवान् भाषत प्रियं मनोहरं च संस्कृतं समस्तदुष्टरक्षसां विनाशकालसूचनं चकार रावणाग्रतः नयेन वा भयेन वा महाबलो महाचलं समूह्य चौषधिप्रभं भवान् ररक्ष्य लक्ष्मणं भयावहे महावहे महोपकारिणं तदा भवन्तमात्मबान्धवं समस्तलोकबान्धवोऽप्यमन्यत स्वयं विभो भवांश्च यत्र यत्र तत् शृणोति रामकीर्तनं करोति तत्र तत्र भो सभास्पमस्तकाञ्जलिं प्रदेहि मे जनासुत त्वदीयभक्तिवैभवं विदेहि मे निरञ्जनं
च रामदासदासताम् अगण्य पुण्यवान् भवान् अनन्यधन्यजीवनः विमुच्य मौक्तिकस्रजं ददोधरात्मजा मुदा भवन्तमालिलिङ्गयद् रघुत्तमः स्वयं वदन् इदं हि मे हनुमतः प्रदेय सर्वमित्यहो विदेहराजनन्दिनी मनोहरे वरे परे विदेहमुक्तिदायके विदेहि मे मनोहरे क्षणं क्षणं निरीक्षणं भवेद्यथा मयि प्रभो तथा निवेदयस्वमद्यशां दशाननान्तकी इदं च पञ्चचामरं गृहाणदासकल्पितं समीरणात्मसम्भव प्रमोदमानचेतसा रिपून् षडान्तरान् विनाशयासु दुर्मदान् पुनर्भवाख्यकरदमात् विमुच्य पाहि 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 माम् नमोऽस्तु ते हनुमते दयावते मनोगते सुवर्णपर्वताकृते नभस्वतः सुतायते न चाञ्जनेयते समो जगत्त्रये महामते पराक्रमे वचः कमे समस्तसिद्धिसङ्क्रमे रविं ग्रसिष्णुरुत्पतन् फलेच्छया शिशुर्भवान् रवेर्गृहीतवामनो समस्तवेदशास्त्रकम् भवन्मनोज्ञभाषणं बभूव कर्णभूषणं रघुत्तमस्य मानसाम्बुजस्य पूर्णतोषणं धरात्मजापतिं भवान् विभावयन् जगत्पतिं जगाम रामदासतां समस्तलोकविसृतां विलङ्घ्य वारिधिं जवात् विलोक्य दीनजानकीं दशाननस्य मानसं ददाह लङ्कया समं विलोक्य मातरं कृशां दशाननस्य तद्वने भवान् भाषत प्रियं मनोहरं च संस्कृतं समस्तदुष्टरक्षसां विनाशकालसूचनं चकार रावणाग्रतः नयेन वा भयेन वा महाबलो महाचलं समूह्य चौषधिप्रभं भवान् ररक्ष्य लक्ष्मणं भयावहे महावहे महोपकारिणं तदा भवन्तमात्मबान्धवं समस्तलोकबान्धवोऽप्यमन्यत स्वयं विभो भवांश्च यत्र यत्र तत् शृणोति रामकीर्तनं करोति तत्र तत्र भो सभास्पमस्तकाञ्जलिं प्रदेहि मे जनासुत त्वदीयभक्तिवैभवं विदेहि मे निरञ्जनं च रामदासदासताम् अगण्यपुण्यवान् भवान् अनन्यधन्यजीवनः विमुच्य मौक्तिकस्रजं ददोधरात्मजा मुदा भवन्तमालिलिङ्गयद् रघुत्तमः स्वयं वदन् इदं हि मे हनुमतः प्रदेय सर्वमित्यहो विदेहराजनन्दिनी मनोहरे वरे परे विदेहमुक्तिदायके विदेहि मे मनोहरे क्षणं क्षणं निरीक्षणं भवेद्यथा मयि प्रभो तथा निवेदयस्वमद्यशां दशाननान्तकी इदं च पञ्चचामरं गृहाणदासकल्पितं समीरणात्मसम्भव प्रमोदमानचेतसा रिपून् षडान्तरान् विनाशयासु दुर्मदान् पुनर्भवाख्यकरदमात् विमुच्य पाहि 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 माम् नमोऽस्तु ते हनुमते दयावते मनोगते सुवर्णपर्वताकृते नभस्वतः सुतायते न चाञ्जनेयते समो जगत्त्रये महामते
पराक्रमे वचः कमे समस्तसिद्धिसङ्क्रमे रविं ग्रसिष्णुरुत्पतन् फलेच्छया शिशुर्भवान् रवेर्गृहीत्वा मनो समस्तवेदशास्त्रकम् भवन्मनोज्ञभाषणं बभूव कर्णभूषणं रघुत्तमस्य मानसाम्बुजस्य पूर्णतोषणं धरात्मजापतिं भवान् विभावयन् जगत्पतिं जगाम रामदासतां समस्तलोकविसृतां विलङ्घ्य वारिधिं जवात् विलोक्य दीनजानकीं दशाननस्य मानसं ददाह लङ्कया समं विलोक्य मातरं कृशां दशाननस्य तद्वने भवान् भाषत प्रियं मनोहरं च संस्कृतं समस्तदुष्टरक्षसां विनाशकालशोचनं चकार रावणाग्रतः नयेन वा भयेन वा महाबलो महाचलं समूह्य चौषधिप्रभं भवान् ररक्ष्य लक्ष्मणं भयावहे महावहे महोपकारिणं तदा भवन्तमात्मबान्धवं समस्तलोकबान्धवोऽप्यमन्यत स्वयं विभो भवांश्च यत्र यत्र तत् शृणोति रामकीर्तनं करोति तत्र तत्र भो सभास्पमस्तकाञ्जलिं प्रदेहि मे जनासुत त्वदीयभक्तिवैभवं विदेहि मे निरञ्जनं च रामदासदासताम् अगण्यपुण्यवान् भवान् अनन्यधन्यजीवनः विमुच्य मौक्तिकस्रजं ददौ धरात्मजा मुदा भवन्तमालिलिङ्गयद् रघुत्तमः स्वयं वदन् इदं हि मे हनूमतः प्रदेय सर्वमित्यहो विदेहराजनन्दिनी मनोहरे वरे परे विदेहमुक्तिदायके विदेहि मे मनोहरे क्षणं क्षणं निरीक्षणं भवेद्यथा मयि प्रभो तथा निवेदयस्वमद्यशां दशाननान्तकी इदं च पञ्चचामरं गृहाणदासकल्पितं समीरणात्मसम्भव प्रमोदमान चेतसा रिपून् षडान्तरान् विनाशयासु दुर्मदान् पुनर्भवाख्यकर्दमात् विमुच्य पाहि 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 माम् नमोऽस्तु ते हनूमते दयावते मनोगते सुवर्णपर्वताकृते नभस्वतः सुतायते न चाञ्जनेयते समो जगत्त्रये महामते पराक्रमे वचः कमे समस्तसिद्धिसङ्क्रमे रविं ग्रसिष्णुरुत्पतन् फलेच्छया शिशुर्भवान् रवेर्गृहीत्वा मनो समस्तवेदशास्त्रकम् भवन्मनोज्ञभाषणं बभूव कर्णभूषणं रघुत्तमस्य मानसाम्बुजस्य पूर्णतोषणं धरात्मजापतिं भवान् विभावयन् जगत्पतिं जगाम रामदासतां समस्तलोकविसृतां विलङ्घ्य वारिधिं जवात् विलोक्य दीनजानकीं दशाननस्य मानसं ददाह लङ्कया समं विलोक्य मातरं कृशां दशाननस्य तद्वने भवान् भाषत प्रियं मनोहरं च संस्कृतं समस्तदुष्टरक्षसां विनाशकालशोचनं चकार रावणाग्रतः नयेन वा भयेन वा महाबलो महाचलं समूह्य चौषधिप्रभं भवान् ररक्ष्य लक्ष्मणं भयावहे महावहे महोपकारिणं तदा भवन्तमात्मबान्धवं समस्तलोकबान्धवोऽप्यमन्यत स्वयं विभो
भवांश्च यत्र यत्र तत् शृणोति रामकीर्तनं करोति तत्र तत्र भो सभास्पमस्तकाञ्जलिं प्रदेहि मे जनासुत त्वदीयभक्तिवैभवं विदेहि मे निरञ्जनं च रामदासदासताम् अगण्यपुण्यवान् भवान् अनन्यधन्यजीवनः विमुच्य मौक्तिकस्रजं ददोधरात्मजा मुदा भवन्तमालिलिङ्गयद् रघुत्तमः स्वयं वदन् इदं हि मे हनुमतः प्रदेय सर्वमित्यहो विदेहराजनन्दिनी मनोहरे वरे परे विदेहमुक्तिदायके विदेहि मे मनोहरे क्षणं क्षणं निरीक्षणं भवेद्यथा मयि प्रभो तथा निवेदयस्वमद्यशां दशाननान्तकी इदं च पञ्चचामरं गृहाणदासकल्पितं समीरणात्मसम्भव प्रमोदमानचेतसा रिपून् षडान्तरान् विनाशयासु दुर्मदान् पुनर्भवाख्यकर्दमात् विमुच्य पाहि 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 माम् नमोऽस्तु ते हनुमते दयावते मनोगते सुवर्णपर्वताकृते नभस्वतः सुतायते न चाञ्जनेयते समो जगत्त्रये महामते पराक्रमे वचः कमे समस्तसिद्धिसङ्क्रमे रविं ग्रसिष्णुरुत्पतन् फलेच्छया शिशुर्भवान् रवेर्गृहीतवामनो समस्तवेदशास्त्रकम् भवन्मनोज्ञभाषणं बभूव कर्णभूषणं रघुत्तमस्य मानसाम्बुजस्य पूर्णतोषणं धरात्मजापतिं भवान् विभावयन् जगत्पतिं जगाम रामदासतां समस्तलोकविश्रुतां विलङ्घ्य वारिधिं जवात् विलोक्य दीनजानकीं दशाननस्य मानसं ददाह लङ्कया समं विलोक्य मातरं कृशां दशाननस्य तद्वने भवान् भाषत प्रियं मनोहरं च संस्कृतं समस्तदुष्टरक्षसां विनाशकालशोचनं चकार रावणाग्रतः नयेन वा भयेन वा महाबलो महाचलं समुह्य चौषधिप्रभं भवान् ररक्ष्य लक्ष्मणं भयावहे महावहे महोपकारिणं तदा भवन्तमात्मबान्धवं समस्तलोकबान्धवोऽप्यमन्यत स्वयं विभो भवांश्च यत्र यत्र तत् शृणोति रामकीर्तनं करोति तत्र तत्र भो सभास्पमस्तकाञ्जलिं प्रदेहि मे जनासुत त्वदीयभक्तिवैभवं विदेहि मे निरञ्जनं च रामदासदासताम् अगण्यपुण्यवान् भवान् अनन्यधन्यजीवनः विमुच्य मौक्तिकस्रजं ददोधरात्मजा मुदा भवन्तमालिलिङ्गयद् रघुत्तमः स्वयं वदन् इदं हि मे हनुमतः प्रदेय सर्वमित्यहो विदेहराजनन्दिनी मनोहरे वरे परे विदेहमुक्तिदायके विदेहि मे मनोहरे क्षणं क्षणं निरीक्षणं भवेद्यथा मयि प्रभो तथा निवेदयस्वमद्यशां दशाननान्तकी इदं च पञ्चचामरं गृहाणदासकल्पितं समीरणात्मसम्भव प्रमोदमानचेतसा रिपून् षडान्तरान् विनाशयासु दुर्मदान् पुनर्भवाख्यकर्दमात् विमुच्य पाहि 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 माम्